ॐ गजाननं भूतगणातिसेवितं कवित्तजम्बूफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां श्रीहयग्रीवमुपास्महे। नारायणपट्टस्य कवे अधिमनोहरं नारायणीयम् इति यस्तोत्रं जयति भावनम्। पीताम्बरं करविराजितसङ्गचक्रं कौमोदगी सरसिजं करुणासमुद्रं राधासहायम् अधिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। 38வது தசகம் ஸ்ரீகிருஷ்ணாவதாரம். आनन्दरूप भगवन्नयितेऽवतारे प्राप्ते प्रदीप्तभवदङ्गनिरीयमाणैः कान्तिव्रजैरिव गनागनमण्डलैर्द्याम् आवृण्वती विरुरुचे किल वर्षवेला। आसासु शीधलधरासु पयोददोये आसासिधाप्ति विवशेषु च सज्जनेषु नैसागरोदयविधौ निशिमध्यमायां क्लेशावहस्त्रिजगतां त्वमिहाविरासि। नारायण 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 नारायण। बाल्यस्पृशापि वपुषा तदुषा विभूतिर्उद्यत्किरीकटकाङ्गदहारभासा सङ्कारिवारि जगता परिभासितेन मेघासितेन परिलेसितसूदिगेहे वक्षस्थली सुखनिलीनविलासिलक्ष्मी अन्दाक्षलक्षितकटाक्षविमोक्षभेदैः तन्मन्दिरस्य कलकंसकृतामलक्ष्मीम् उन्मार्जयन्निव विरेचितवासुदेव। सौरीस्तुधीरमुनिमण्डलसेदसोऽभि दूरस्थितं बबुरुदीक्ष निजेक्षणाभ्याम् आनन्दबाष्पपुलगोद्गमगद्गदात्र दुष्टावदृष्टिमकरन्दरसम्भवन्तम् देवप्रसीद परपूरुषताभवल्ली निर्लूनिदात्र समनेत्रकलाविलासिन् केदानभा गुरुकृपा गुरुभिक्कटाक्षैः इत्यादितेन मुदितेन शिरं नुदोबुः। मात्रा च नेत्रसलिलास्तृतगात्रवल्या स्तोत्रैरभिष्टुदगुणकरुणालयस्त्वं प्राचीनजन्मयुगलं प्रतिबोध्यदाभ्यां माधुर्किरादधितमानुषबालवेषं त्वत्प्रेरितस्तदनुनन्दतनूजयाते यत्यासमारचयितुं सहि सूरसूनुः। त्वां हस्तयोरधित चित्तविधार्यमार्यैः अम्बोरुहस्तकलहंसकिचोररम्यं जाता तदा पशुपसत्मनियोगनिद्रा निद्रा विमुद्रितमदा कृतपौरलोघम्। त्वत्प्रेरणात् किमिव चित्रमचेदनैर्यत् द्वारैः स्वयं व्यकटि सङ्कटितैः सुखाटं शेषेण भूरिपणवारितवारिणात् स्वैरं प्रदर्शितपतो मणिदीपितेन त्वां धारयन् स खलु धन्यधमप्रदस्ते सोऽयं त्वमीश मम नाशय रोगवेगान्। श्रीहरये नमः। श्रीगुरुवायूरप्पा चरणं। नारायणाखिल गुरो भगवन् नमस्ते। पोन्नु गुरुवायूरप्पने चरणं। आनन्दचिन्मयने चरणं। चोटाणिक्करै अम्मये चरणं। பண்ணிட்டேன்.